நாராயணியம் தசக்க முப்பது வாமன வாமன அவதாரம் ஸ்ரீஹரியே நமக गोपिका जीवनस्मरणं गोविन्द गोविन्द शक्रेण संयति कतोऽपि बलिर्मत्मा शुक्रेण जीवित तनुः क्रतुवर्दितोष्मा विक्रान्तिमान् बयनिलीन सुरां त्रिलोकीं चक्रे वशेष तव चक्रमुकादबीतः पुत्रातिदर्शनवशादतिर्विशन्ना तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनम् अदुदितं कृपयो व्रताख्यं सा द्वादशाखमचर त्वयि भक्तिपूर्णा तस्या वदौ त्वयि निली नमते रमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः च भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपि तपसि सन्निदत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विदात्रा प्रासूत च प्रकट प्रकटवैष्णव दिव्यरूपम् साद्वादशी श्रवण पुण्यदिने भवन्तं पुण्याश्रमं तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरगणे कृततुर्यघोषे भद्वाञ्जलिं जय जयीति नुतः पितृभ्यां त्वं तत्क्षणे पटु टुरूपमादातिमुखी दण्डाजिनाक्षवलयादिभिरच्यमाणक दे दीप्यमाणव त्वं प्रस्थिता बलिगृहं प्रकृताश्वमेदम् गात्रेण भाविमहिमोचितगौरवं प्राग् व्यावृण्वतेव धरणिं चलय छत्रं परोष्मरण नाम् इवा ददानो दण्डं च दानव जनेष्विव सन्निधातुं तां नर्मदोत्तरतटे दशालाम् आसे दुषि त्वस्मान् किमेष दखनो नु सनत्कुमारक योगीनुकोयमिति शुक्रमुकैश शङ्के आनीतमाशु भृगुभिर्मखसाभिभूतैः त्वां रम्यरूपमसुरः कावृताङ्गक भक्त्या समेत्य सुकृति परिणिज्य पादौ तत्तो यमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवं सजतया क्रतुभिर्द्विजेषु विश्वासतोऽनु तदिदम् दितिजोऽपिलेबे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यम् स त्वं विभो गुरुपुरालय पालये ताका श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द